य च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः शुष्णाय च चक्षुषाय च नमः शूराय चावभेदिने च नमो बिल्बिने च कवचिने च श्रवाौ कवचिने च नमः नमः शूराय चावभेदिने च नमो बिल्बिने च कवचिने च नमो बिल्बिने च वरुधिने च नमः श्रुत्याय च श्रुतसेनाय च नमो तुभ्याय च अन्याय च नमो दृष्णवे च प्रविशाय च नमो निषङ्गिने च शूधिपते च नमः शिष्णसवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पठ्याय च नमः काट्याय च ईव्याय च